कथा। नवनीतचोरः श्रीकृष्णः। श्रीकृष्णः बालकः, तस्य नवनीतं बहु प्रियम्। एकदा एका गोपिका घटे नवनीतं स्थापयति। अनन्तरं सा बहिः गच्छति। श्रीकृष्णः, बलरामः, अन्यबालकाः च तत्र आगच्छन्ति, नवनीतं खादन्ति। गोपिका आगच्छति, पश्यति, घटे नवनीतं नास्ति। अग्रिमदिने सा नवनीतं घटे स्थापयति, घटं रज्जुना उपरि लम्बयति। अनन्तरं सा बहिः गच्छति। सर्वे बालकाः तत्र आगच्छन्ति, पश्यन्ति, घटः उपरि अस्ति। श्रीकृष्णः एकम् उपायं चिन्तयति। कृष्णः बलरामं वदति, अधः तिष्ठतु इति। तदा बलरामः अधः तिष्ठति। बलरामस्य उपरि श्रीकृष्णः तिष्ठति। श्रीकृष्णः घटं प्राप्नोति। घटं बलरामाय ददाति। बलरामः नवनीतं मित्राय ददाति। एवं सर्वे मिलित्वा नवनीतं खादन्ति। गोपिका आगच्छति, पश्यति, घटे पुनः नवनीतं नास्ति। अग्रिमदिने सा नवनीतं घटे पुनः स्थापयति। घटं रज्जुना उपरि पुनः लम्बयति। रज्जुमूले एकां घण्टां स्थापयति। बालकाः तत्र आगच्छन्ति, पश्यन्ति, घटः उपरि अस्ति, तत्र घण्टा अपि अस्ति। कृष्णः घण्टां वदति, हे घण्टे, शब्दं मा करोतु, ईश्वरस्य आज्ञा इति मत्वा घण्टा शब्दं न करोति। पुनः बलरामः अधः तिष्ठति। बलरामस्य उपरि श्रीकृष्णः। श्रीकृष्णः घटं स्वीकरोति, बलरामाय ददाति। बलरामः नवनीतं मित्राय ददाति। सर्वाणि मित्राणि नवनीतं खादन्ति। अन्ते श्रीकृष्णः नवनीतं खादति, किन्तु तदा एव घण्टा उच्चैः शब्दं करोति, टान् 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 टान्। तत् श्रुत्वा कृष्णः क्रुद्धः भवति। सः घण्टां पृच्छति, हे घण्टे, मम खादनसमये किमर्थं शब्दं करोति? तदा घण्टा वदति, हे कृष्ण, एषः मम कुलधर्मः। यदा ईश्वरस्य नैवेद्यं भवति तदा घण्टाशब्दः भवति। भवान् तु जगदीश्वरः, अतः भवतः खादनसमये अहं शब्दं करोमि। श्रीकृष्णः हसति, आनन्देन नवनीतं खादति। कृष्णं वन्दे जगद्गुरुम्।